इदं पवित्रं पापघ्नम् इदं पवित्रं पापघ्नम् इदं पवित्रं पापघ्नम् पुण्यं वेदैश्च सम्मितम् पुण्यं वेदैश्च सम्मितम् पुण्यं वेदैश्च सम्मितम् इदं पवित्रं पापघ्नम् पुण्यं वेदैश्च सम्मितम् इदं पवित्रं पापघ्नम् पुण्यं वेदैश्च सम्मितम् इदं पवित्रं पापघ्नम् पुण्यं वेदैश्च सम्मितम् यः पठेद् रामचरितम् यः पठेद् रामचरितम् यः पठेद् रामचरितम् सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते सर्वपापैः प्रमुच्यते यः पठेद् रामचरितम् सर्वपापैः प्रमुच्यते यः पठेद् रामचरितम् सर्वपापैः प्रमुच्यते यः पठेद् रामचरितम् सर्वपापैः प्रमुच्यते इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते।